त्राय गच्छ। ओम यः गच्छ त्राधिस्थान गुरुवो पूजा गृहाण आवाहन संस्थापन सन्ध्यान हृदय शिरसि स्वात्रिघारवसुर कवचा हुं नेत्र तयावसुर करतल करपुष्टाभ्याङ्गस्त्राय फट ध्येन मुद्रा अमृतीकरण महामुद्रा परिमीकरणानि दशमुद्रा दर्शयन्। ओं वैश्वनराय जातवेदसे यः वः कर्म सम्पादने नाम जोग्नवग्न भूर्वस्व वैश्वमहे दुर्गाक्ष धीमहि स्तनवर्धे प्रचोदयात्। वैश्वनराय विद्महे ओं विरूपाक्ष धीमहि स्तनवर्धे प्रचोदयात्। वैश्वनराय जातवेदसे यः वः कर्म सम्पादने इन्द्राय स्वाहा। इन्द्राय दक्षिणाधारः। ओं भूर्वस्वग्नये अग्नये स्वाहायं अग्नये पश्चिमाधार समाय स्वाहायं समाय उत्तराधार एता चतुर्धिग देवी देवता चतुर्आहुति परिमिता अग्नि सन्तुष्टा वरदा भव। यस्यस्ते चतुर्वर्ग फलदेहि यजमानय सुखिनो भव। पूर्वस्व यजमानय सुखिनो भवहम्। ओं भूर्भुवस्वहं दशुन विद्महे विरूपाक्ष धीमहि स्तनवर्णे प्रचोदयात्। भूर्भुवस्व वैश्वविद्महे विरूपाक्ष धीमहि स्तनवर्णे प्रचोदयात्। वैश्वनराय विद्महे देवता चतुर्बाहुति परिमिता अग्नि सन्तुष्टा वरदा भव। ओं यस्यस्ते गरुडे हुम प्रसुधन्ति प्रयच्छ मे चतुर्वर्ग फलदेहि यजमानय सुखिनो भवहम्। ओं भूर्भुवस्वहम् ओं गणनत्वा गणपति हवामहे। ओं प्रणत्वा प्रियपति हवामहे। ओं निधनत्वा निधिपति गुरु हवामहे वसोमहं। भूर्भुवस्व गणपतये स्वाहा इदं नमो गणेशाय। भूर्भुवस्व गणत्वा गणपति गणपतये स्वाहा इदं नमो गणेशाय। भूर्भुवस्व गणनत्वा गणपति हवामसो गणपतये स्वाहा इदं भूर्भुवस्व नमो गणेशाय। भूर्भुवस्व नमो नारायणाय। भूर्भुवस्व इदं दश नमो नारायणाय। तद्विष्णु परमपद सदा प्रसिद्ध सुरवे दिविभ्यो चखुरादतः नमो नारायणाय। भूर्भुवस्व नमो नारायणाय। ॐ तद्विष्णु परमपद सदा प्रसिद्ध सुरदिभ्यो चखुरातः विष्णवे नमो नारायणाय स्वाहाय नारायणाय। ॐ त्र्यम्बकं यदामय सुगन्धि पृष्टिवर्धनं रुवारुगं धिनश्चमुत्रमुखियमावृदा त्र्यम्बकाय महारुद्राय नमो शिवाय स्वाहाय त्र्यम्बकाय त्र्यम्बकाय महारुद्राय नमो शिवाय स्वाहाय महारुद्राय त्र्यम्बक नमो शिवाय स्वाहाय महारुद्राय। तस्य पत्नी अम्बिकाय दुर्गाय अम्बि अम्बिके अम्बालिके नमान्य कश्चन काम्बिलवासिनी भूर्भुवस्व अम्बिकाय दुर्गाय स्वाहायदं अम्बिकाय दुर्गाय स्वाहायदं भूर्भुवस्व स्वाहायदं नमो अम्बिकाय दुर्गाय भूर्भुवस्व स्वाहायदं नमो अम्बिकाय दुर्गाय। ओं जवाकुसुमसङ्घासं काश्यपयश्च महादूते धन्तारी सर्वपापाग्नो प्रणतस्मि दिवाकर स्वाहा इदं दिव्यशङ्खं तुषाराभो क्षीरदावर्णसम्भवा हंसं मार्कण्ड प्रकाशक्ति सूर्यनारायणाय भूर्भुवस्व नमो सूर्य नारायणाय। एहि सूर्यं सतजत्वति अनुकम्पा मया भक्ता सूर्यार्घ्यं भूर्भुवस्व भूर्भुवस्व नमो सूर्यनारायणाय। यतः नारायण पञ्चदेवता च धातुर्य आहुति परिन्दा होमे सन्तुष्टा प्रदाहव यस्यस्ते गरुडे होम प्रसुषन्ति प्रयस मे चतुर्वर्ग फलदेहि यजमानय सुखिनो भवः। भूर्भुवस्व नमो यजमानस्य सुखिनो भवः। भूर्भुवस्व नमो यजमानस्य सुखिनो भवः। ओं गणनत्वा गणपति भूर्भुवस्व गणपति नमो नारायण पञ्चधाशक्ते आहुति परिमिता होमे सन्तुष्टा वरदा भोजसुचतुर्वर्ग फलदेहि सुखिनो भव। भूर्भुवस्व नारायण पञ्चदेवता चतुर्धा श्रुति भुवं स्वाहा इदं भुवः स्वाहा स्वाहा इदं स्वाहा भूर्भुवः भर्गोदेवस्याधिमयि धेनोऽयं प्रचोदयात्। ओं भूर्भुवस्वस्थानेश्वरि नमस्तुभ्यः रूपसख्यप्रदायिने स्थानकाम प्रद्योदेवी सदा मङ्गलकारिणि मङ्गलदायिनी ग्रामदेवते स्वाहा इदं मा बुढी आगुळाई देवी जद ग्रामे जदर्णे चतुर्भाया क्रमावच्छ ग्रामदेवती स्वाहा इदं भूर्भुवस्व मा बुढी आगुळाई देवी जद ग्रामे जदर्णे चतुर् ग्रामदेवती स्वाहा इदं भूर्भुवस्व मा बुढी आगुळाई देवी। ओं भूर्भुवस्व जद ग्रामे जदर्णे चतुर्भाया क्रमावच्छ ग्रामदेवती स्वाहा इदं भुवा बुढी आगुळाई देवी जद ग्रामे जदर्णे चतुर्भाया क्रमावच्छ ग्रामदेवती स्वाहा इदं मा बुढी आगुळाई देवी। ओं भौरवस्वस्थानेश्वरी नमस्तुभ्य रूपसख्य प्रदायिने स्तनकाम प्रद्योदेवी मालो सदा मंगलकारिणी मंगलदायिनी ग्रामदेवती स्वायं भौरवस्व मा बुढ़िया बुढ़ाई देवी भौरवस्वयं गुरु ब्रह्मा गुरु विष्णु गुरुदेव महेश्वर गुरु साक्षात् परम ब्रह्म तस्मै श्री गुरवे नमः। भूर्भुवस्व देवस्वादि परम अश्विनी कुमाराय स्वाहा। ओं भूर्भुवस्व देवस्वादि अश्विनी कुमाराय स्वाहा। ओं सर्वदेवीभ्य स्वाहा सर्वदेवताभ्य स्वाहा। भूर्भुवस्व मा त्रिपुरादि वृन्दावद्य विधासुपहाराय अग्निसन्तुष्टाप्रदामस्तु सिद्ध्यों प्रबुधे सिद्ध्यो दविपरापद सम्पूर्ण पुनरपद पूर्णानां द्वितीया रुद्रा स्वाहायं पूर्णे पूर्णथ पूर्णकामाय ओं शान्ति देवादि शान्ति प्रभु मातृपुरादि वृन्दावती सुप्रभृतिनवग्रह एकादशदा फलदा भवन्तु शुभं भवन्तु शुभानि भवन्तु। घंटा बजा अवश्य बजार बजा सेपटे बुलिया तो तळु बोला से पुष्पांजलि आगे ठिया होछ पुष्पांजलि से एटी धाड़ी ठिया। ओं जंग जंग जगत माता जय जगत जनहिता मालो जोगिनी जोगमाया जंग जंग चंद्रहासा सकित सहचरा सचराचर शुभ्रकेश डंग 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 डांकिनी मालो डाका हाका प्रभागा रंग रंग रक्त माता रुधिरंग गणौ पान्तु मानং देवी दुर्गे अंबिकाय दुर्गाय भूर्भुवस्वमा ह्रीं क्लीं वृंदावत देवी पिलामानଙ୍କୁ विद्या प्रदायन पूर्वक समस्त रिष्टा रिष्ट कष्ट ग्रह रिष्ट खंडन करन्तु मा त्रिपुरा आदि वृंदावत आनंद कबार हरि बोल हरि बोल देउटे हरि बोल हरि बोल। पादपति में ध्यान पुष्पांजलि समर्पयामि समर्पय स्वः जगविजित मयदेव परित्राण एकदम जल त्रिपुरा देवी वृंदावती महासंभोपहाराय दृष्टिपात अमृतमस्ति जैन मुद्रा महामुद्रा परिमितनाय संग पंगाय भूर्भुवस्व मा त्रिपुरा देवी वृंदावती। भूर्भुवस्व गणपति ग्रहणपूजित पंचदेवता स्वस्थान गच्छ अग्नय स्वस्थान गच्छ। मुंडय नमस्कार करो प्रभु सर्वे एकादशदा।